ध्येयमन्त्रं वदामः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। शुभसायं सर्वेभ्यः। इदानीम् एकादशः पाठः कोऽयं रामेश्वरः इति चलति। पुटसङ्ख्या 22,100 122। एतावत्पर्यन्तं समासः इत्युक्ते किं, तस्य सोपानानि कानि इति वयं पठितवन्तः। नमस्कारः महोदय। नमस्कारः, स्वागतम्। सन्धिः समासः अनयोः मध्ये भेदः अस्ति। सन्धिः अक्षरद्वयस्य संयोगः, समासः पदद्वयस्य योगः। రెండు పదాలు కలవడం సమాసం అవుతుంది, రెండు అక్షరాలు కలవడం అనేటువంటిది సంధి. తెలుగు భాషాయాं वयं सन्धिनियमान् पठितवन्तः। सर्वसन्धीन् प्रथमपाठत्रये वयं पठितवन्तः। समसनं समासः इति समासस्य अर्थः। समसनं समासः, సమసనం ఇత్యుక్తే किं, రెండు వేరు అర్థాల్లో కలిగినటువంటి రెండు పదాలు కలిసి ఒక పదముగా ఒక అర్థములో తయారవడము సమాసः। ఏకార్థీ భావः अथवा ఏకపదీభవనం समासः इति वयं वदामः। उदाहरणमपि वयं पठितवन्तः। सीतापतिः, सीता इत्युक्ते दशरथस्य स्नुषा, रामस्य पत्नी, जनकस्य पुत्री, कौसल्यायाः स्नुषा, लवस्य माता इति वयं जानीमः। पतिः इत्युक्ते भर्ता, प्रभुः, नायकः इत्यादयः अर्थाः सन्ति। देवः इत्यपि अर्थाः सन्ति। सीता गच्छति इति पदवाक्यस्मरणानन्तरम् एका महिला अथवा दशरथस्य स्नुषा, रामस्य पत्नी गच्छन्ति अस्माकं बुद्धौ आगच्छति। అంటే సీత గచ్చతి అనే వాక్యం అనగానే సీతాదేవి నడుచుతూ వెళుతూ ఉండగా మనకు కనబడుతుంది మన మనస్సులో. పతిః కార్యం కరోతి इति वाक्यस्मरणानन्तरं कस्याः इति प्रश्नः भवति, अथवा सर्वेपि स्वपतेः स्मरणं कुर्वन्ति। नाम स्वस्य प्रभोः, स्वस्याः भर्तुः च स्मरणं कुर्वन्ति। तर्हि पतिशब्दस्य अर्थः भिन्नार्थी अस्ति, सीता इति शब्दः भिन्नार्थी अस्ति। किन्तु सीतापतिः मंदिरे अस्ति, अथवा सीतापतिः भक्तान् रक्षति इति वाक्यस्मरणानन्तरं सीतापतिति वाक्यस्मरणेन अस्माकं बुद्धौ कः आगच्छति? रामः। सीता नागच्छति, अथवा स्वस्य पतिः, स्वस्य बास् अथवा प्रभुः स्मरणेन आगच्छति। रामः मर्यादापुरुषोत्तमः दशरथस्य पुत्रः स्मरणे आगच्छति। रामः इति पदम् अर्थं सीता इत्यस्य पदस्य नास्ति। रामः इति पदस्य अर्थः सीता इति पदे नास्ति, पतिः इति पदे नास्ति। किन्तु రెండు వేరు అర్థాల్లో ఉన్న పదాలు కలిసి ఆ అర్థాన్ని బోధించేటువంటి సామర్థ్యాన్ని పొందుతాయి. ఆ సామర్థ్యాన్నే సమాసః అంటారు. దాన్నే సమసనం అని కూడా అంటారు. तर्हि सः समासः भवति। तत्र किं भवति? न्यूनातिन्यूनं पदद्वयं भवति, एकस्य पदस्य समासः न भवति। एकवारं यत् पठितं तदेव स्मारयन् अस्मि। न्यूनातिन्यूनं कति पदानि भवेयुः समासे? पदद्वयं।
बहूनि पदानि अपि भवितुम् अर्हन्ति न्यूनातिन्यूनं पदद्वयं पूर्वपदस्य किं नाम अस्ति प्रथमपदस्य पूर्वपदं द्वितीयपदस्य उत्तरपदं समासस्य अर्थबोधकं वाक्यं भवति यथा सीतायाः पतिः सीतापतिः इति पदस्य अर्थः कः सीतायाः पतिः इति वाक्यं तस्य वाक्यस्य नाम भवति विग्रहवाक्यम् अत्र अस्ति 122 मध्ये आदौ द्रष्टुं शक्नुवन्ति पुरुषोत्तमः इति समस्तं पदं पुरुषेषु उत्तमः इति असमस्तं पदम् अथवा व्यस्तं पदम् इति वदन्ति तस्यैव नाम విగ్రహవాక్యం అంటే సమాసము జరిగిన తరువాత లేదా సమాసం జరిగే ముందర సమస్త పదము యొక్క అర్థాన్ని తెలిపేటువంటి వాక్యానికి విగ్రహవాక్యం ఇత్యర్థः తర్హి సమాసస్య ప్రథమం సోపానం విగ్రహవాక్యం విగ్రహవాక్యస్య అనంతరం ద్వితీయం సోపానం प्रतिपदं विभक्ति प्रत्ययानां विश्लेषणं यथा पुरुषेषु उत्तमः इति विग्रहवाक्यं प्रथमं सोपानम् अनन्तरं किं कुर्मः पुरुष सुप् सुप् इत्युक्ते सप्तमी विभक्ति बहुवचन प्रत्ययः सुप् इति कः प्रत्ययः विभक्ति प्रत्ययः विभक्ति प्रत्ययः उत्तमः इति प्रथमा विभक्तिः अस्ति पुरुषेषु इत्यत्र सप्तमी बहुवचनम् उत्तमः इति प्रथमा विभक्ति एकवचनं तर्हि द्वितीय सोपाने विभक्ति प्रत्ययानां भेदः विभाजनं करणीयम् అంటే మూలపదం ఇది పురుష అనేటువంటిది మూలపదం దానికి ఏం పదం ఏమి పేరు చెప్పుకున్నాం మనము ప్రాతిపదికం ప్రాతిపదికం క్రియాపదस्य మూలం धातुः शब्दरूपाणां मूलं किं भवति प्रातिपदिकं पुरुषः इत्यस्य प्रातिपदिकं पुरुष सीता इत्यस्य प्रातिपदिकं सीता गुरुः इत्यस्य प्रातिपदिकं गुरु एवं तर्हि पुरुष विभक्तिप्रत्ययः सु उत्तम विभक्तिप्रत्ययः सु एवं विभागः करणीयः एतत् द्वितीयं सोपानं प्रथमं सोपानं किं विग्रहवाक्यं द्वितीयं सोपानं किं विभक्ति प्रत्ययां विभाजनं पुरुषेषु प्लस् उत्तम विभजनम् अनन्तरं विभजनम् इदानीम् अत्र पुरुषशब्दः पूर्वमस्ति उत्तमशब्दः अनन्तरमस्ति पूर्वपदं किम् उत्तरपदं किमपि निश्चयः अपि करणीयः भवति वयम् अग्रे पठिष्यामः कथं केन आधारेण उत्तमपदं ముందర ఎందుకు రాలేదు పురుషపదం ముందర ఎందుకు వచ్చింది అనేటువంటి నియమం కూడా చేసుకోవాలి అది మూడవ సోపానం తృతీయం సోపానం किं पूर्वपदं किम् उत्तरपदं किम् इति निर्धारणं चतुर्थं सोपानं क्षम्यतां तृतीयं सोपानं విభక్తి ప్రత్యయస్య లోపః సు అనేటువంటి ప్రత్యయాలు ఏవైతే ఉన్నాయో సు అనేటువంటి రెండు వెళ్ళిపోతాయి మూడవ సోపానంలో తృతీయ సోపానే విభక్తి ప్రత్యయస్య లోపః పురుష ఉత్తమ ఇత్యేవ తిష్టతి నాలుగవ సోపానములో ఏం చేయాలి పూర్వపదం ఏది ఉత్తర పదం ఏది నిర్ధారణ చేసుకోవాలి అది ఇక్కడ చెప్పలేదు తర్వాత మనకి వస్తుంది పంచమం సోపానం किं करणीयं संधिः भवति चेत् संधिः करणीयः संधिः न भवति चेत् न करणीयः यथा पुरुष उत्तम अत्र संधिः भवति वा न वा भवति महोदय भवति कः संधिः गुणसन्धिः सीतापतिः इत्यत्र संधिः भवति वा न वा भवति महोदय तत्र संधिः नास्ति ఎందుకంటే స్వరాలు ఉత్తర పదంలో స్వరము పూర్వపదంలో హల్లు కానీ లేదు పూర్వపదంలో హల్లు ఉండి తర్వాత అచ్చు ఉన్న హల్లు ఉన్నా కూడా సంధి జరుగుతుంది లేదు పూర్వపదము పురుషలో ఉన్న అచ్చునకు తర్వాత ఉన్న అచ్చునకు సంధి జరుగుతుంది అచ్చుకి హల్లుకి సంధి జరగదు కాబట్టి పురుషోత్తమ దగ్గర సంధి జరుగుతుంది ఆకి ఊకి योगेश्वर అని ముందర ఉంది ప్రథమం योगेश्वर इत्यत्रापि संधिः भवति सीतापतिः इत्यत्र संधिः न भवति एवं संधिः करणीयम् अन्तिमं सोपानं षष्ठं सोपानं किं तत् पदम् एकं पदं स्वीकृत्य विभक्तिप्रत्ययः पुनः योजनीयः అంటే పురుషోత్తమ అనేది ఒక పదముగా అంచుకుని రామ ప్రాతిపదికం అనంతరం किं कुर्मः रामः
रामौ रामाः रामं रामौ रामान् इति विभक्ति प्रत्ययान् योजयामः वयं 7 విభక్తులలో 3 వచనాల్లో రూపాలు తీసుకుంటాం. అలా సమాసంలో ముందరగా ప్రథమా విభక్తి ఏకవచనంలో ప్రత్యయం చేస్తాం. పురుషోత్తమః, సీతాపతిః, యోగేశ్వరः. యోగేశ్వర ఇది ప్రాతిపదికం సమాసానంతరం. అనంతరం ప్రథమా విభక్తి ఏకవచన యోగేశ్వరः, పురుషోత్తమः, సీతాపతిः ఇత్యాది విభక్తి ప్రత్యయः యోజనీయः. ఇవి 6 సోపానాలు ప్రతి సమాసంలో జరుగుతాయి. షట్ సోపానాన్ని స్మరణే సంతి ఖలు. षट् सोपानं एकवारं प्रथमं विग्रहवाक्यं लिखन्तु कुत्र. प्रथमं विग्रहवाक्यम्, अनन्तरं विभक्तिप्रत्ययानां विभाजनम्. अत्र अस्ति तत् विभक्तिप्रत्ययानां विभाजनं द्वितीयं सोपानं. पुरुष सुप्, उत्तमा सु. तृतीयं सोपानं विभक्तिप्रत्ययानां लोपः, एतस्य लोपः. चतुर्थं सोपानं पूर्वपदं किम् उत्तरपदं किम् इति निर्धारणम्. चतुर्थं सोपानं पूर्वपदं किम् उत्तरपदं किम् इति निर्धारणं. तद् अत्र नास्ति, अग्रे वयं करिष्यामः. पञ्चमं सोपानं सन्धिकार्याणि. सन्धिकार्याणि गुणसन्धिः वृद्धिसन्धिः यदस्ति तत्. अंतिमं षष्ठं सोपानमस्ति प्रथमा विभक्ति एकवचने रूपं. पुरुषोत्तम इति प्रातिपदिकं, प्रथमा विभक्ति एकवचने सुप्रत्यये, पुंलिङ्गे चेत् पुरुषोत्तमः, स्त्रीलिङ्गे चेत् दीर्घः, नपुंसकलिङ्गे चेत् अम् इत्यादीनि कार्याणि भवन्ति. एतानि षट् सोपानानि. कस्यापि सन्देहः अस्ति अत्र? అంటే ఏకవచన రూపాలేనండి అక్కడ తీసుకోవచ్చు. అంటే ఇక్కడ మనకి సమాస కార్యాల్లో ప్రథమ విభక్తి ఏకవచనం చేసుకుంటే చాలు. శ్లోకాలలో వేరు విభక్తుల్లో కూడా ఉంటాయి. ఉదాహరణ కోసం మనం ఈ పాఠం మొదటిలో ఎక్కడ చదువున్నాం మనము? పేజీ నంబర్ 119వ పేజీ ఒక్కసారి చూడండి. కోయం రామేశ్వర అని ఉంది కదా, మహోదయ. దానిలో శ్లోకాల కింద మానాపమానయోః, మాన ఇది ఏకం పదం, అపమానమితి ఏకం పదం, సమాసः అభవత్. మానాపమానయోः ఇత్యత్ర పునః का विभक्तिः अस्ति अत्र? సప్తమి ద్వివచనం. మాన అపమానముల యందు, అందు ఇది సప్తమి, అతః సప్తమి. గుణాతీతः ప్రథమ, హృషీకేశः పునః ప్రథమ, మిత్రారిపక్షయోః ఇత్యత్ర సప్తమి ద్వివచనం. సప్తమి ద్వివచనం. ద్వివచనం, సప్తమి ద్వివచనం. ఇలా ఆ విభక్తి ప్రత్యయాలు శ్లోకంలో ఉన్న పదాన్ని బట్టి మనం చూసుకుంటాము. ఇక్కడ మహాశంఖం ద్వితీయ విభక్తి, శ్రద్ధావిరహితం ద్వితీయ విభక్తి. ఇలా విభక్తులు మళ్ళీ వస్తాయి. కానీ సమాస ప్రక్రియ మనం నేర్చుకునే సందర్భంలో మొదటి సోపానంలో ప్రథమా విభక్తి ఏకవచన ప్రక్రియ వరకు చేసుకుంటాం. స్పష్టం? మహోదయ. మర్యాదా పురుషోత్తమః శ్రీరామः. అహం మర్యాదా పురుషోత్తమం రామం నమస్కరోమి. అత్ర का विभक्तिः अस्ति? अहं रामेण सह गच्छामि. इदानीं पुरुषोत्तम शब्दे का विभक्तिः भवेत्? तृतीय. पुरुषोत्तमेन रामेण सह एव. अहं रामाय फलं ददामि. चतुर्थी. एवं सप्तविभक्तिषु अपि रूपाणि भवन्ति समासस्य. स्पष्टं? तर्हि इदानीम् अग्रे चलामः. एषः समासः कतिविधः इति प्रश्नः भवति. इतः आरभ्य नूतनः पाठः एषः. समासः चतुर्विधः. समासे पूर्वपदस्य उत्तरपदस्य च कश्चन अर्थः भवति. यथा सीता इति पदस्य सीता, पतिः इति शब्दस्य प्रभुः, पतिः, भर्ता इत्यर्थः. समास अनन्तरं किं भवति? एकवारं
पूर्वपदस्य अर्थः प्रधानः भवति, एकवारम् उत्तरपदस्य अर्थः प्रधानः भवति, एकवारं द्वयोः अपि समानः अर्थः भवति, एकवारम् अन्यपदस्य अर्थः प्रधानः भवति। उदाहरणं पश्यामः। उपनगरं, नगरस्य समीपम् इत्यर्थः प्रथमम्। उपनगरम् अथवा उपवासः इति वयं वदामः। उप इत्युक्ते समीपम्, उपनगरम् इत्युक्ते महानगरमु उपनगरम् अने अर्थलो प्रसिद्धमैन कूडा उपनगरम् इत्युक्ते नगरस्य समीपम्। उपनगरं कृषिक्षेत्राणि सन्ति इति वाक्यम्। उपनगरम् इति पदे पदद्वयमस्ति, एकं तु उप, उप इत्युक्ते समीपं, नगरम् इत्युक्ते नगरं, भाग्यनगरं, गुण्टूरु, तिरुपति इति नगरम् इति अर्थाः सन्ति। एवम् उपनगरं क्षेत्राणि सन्ति अथवा उपनगरम् अरण्यम् अस्ति इति वाक्यम्। इदानीम् उपनगरमिति शब्दस्य अर्थः कः? नगरस्य समीपे, नगरस्य समीपं, समीपे अरण्यम् अस्ति। नगरमिति स्वीकुर्मः वा समीपमिति स्वीकुर्मः वा? नगरमिति उप समीपं नगर। हा, तद् इदानीं नगरे उद्यानमस्ति इत्युक्ते नगरस्य मध्ये अस्ति। उपनगरम् अरण्यमस्ति इत्युक्ते नगरस्य मध्ये अस्ति इति अर्थः वा? न, नगरस्य समीपस्थानं, समीपस्थानं। तर्हि समीपस्थानम् इति अर्थः कस्य पदस्य अर्थः? नगरमिति शब्दस्य अर्थः वा उप इति शब्दस्य अर्थः वा? उप इति शब्दस्य एवं तर्हि उपनगरम् इत्यत्र पदद्वये कस्य अर्थस्य प्राधान्यमस्ति? उप, पूर्वपदस्य उप इति पूर्वपदस्य अर्थः प्रधानः। इदानीं द्वितीयं वाक्यं वदामि। रामलक्ष्मणौ गच्छतः, रामलक्ष्मणौ गच्छतः। कः गच्छति? रामः गच्छति वा लक्ष्मणः गच्छति? तर्हि कस्य अर्थः प्रधानः अस्ति? तर्हि उभयपदार्थः प्रधानः, उभयपदस्यापि अर्थः प्रधानः अस्ति। सः समासः अस्ति द्वन्द्वसमासः। तृतीयं वाक्यं वदामि। रामालयः इति पदम्। इदानीम् अहं रामालयं गच्छामि इति वाक्ये अहम् आलयं गच्छामि वा रामं गच्छामि वा? आलयं। तर्हि आलयः इति शब्दस्य आलयः इति अर्थः रामालये इति पदद्वयमस्ति। राम इत्यपि अस्ति, आलय इत्यपि अस्ति। कस्य अर्थः अस्ति एषः? उत्तरपदार्थः विशेषः। आलयः इति शब्दस्य प्रश्नम् अवगच्छन्तु। साक्षात् अर्थं वदन्ति चेत् बुद्धौ न स्प्रविशति। आलयः इति उत्तरपदस्य अर्थः। तर्हि उत्तरपदं यत्र प्रधानं भवति सः भवति तत्पुरुषः। इतोपि द्वितीयम् उदाहरणं वदामि। सीतापतिः, कस्य अर्थः प्रधानः अस्ति? द्वयोऽपि नास्ति। न, पतिः। रामः कः अस्ति? भर्ता अस्ति। कस्याः? सीतायाः। किन्तु पतिः अस्ति सः, अतः सीतापतिः भवति सः। वयं रामं सीतायाः पतित्वेन अत्र दृष्टवन्तः। दशरथपुत्रः इति पदं स्वीकुर्वन्तु, तर्हि दशरथस्य पुत्रः तत्र स्वीकृतः अस्ति। पुत्रस्य अर्थः प्रधानः अस्ति, अतः उत्तरपदार्थः प्रधानः। द्वयोः मध्ये भेदम् अवगच्छन्तु। अतः उत्तरपदम् अर्थं प्रधानमस्ति स्वीकुर्मः, अतः उत्तरपदार्थः प्रधानः। सः समासः अस्ति तत्पुरुषसमासः। चतुर्थमस्ति नीलकण्ठः। नीलकण्ठः कैलासे निवसति। नीलमित्युक्ते नीलवर्णः।
कण्ठः इत्युक्ते गात्रं कण्ठः कण्ठस्थानम् इत्यर्थः। नीलकण्ठं नमामि इति वाक्ये वयं नीलवर्णं नमस्कुर्मः वा कण्ठं नमस्कुर्मः वा? कण्ठं नीलकण्ठं परमेश्वरं नमस्कुर्मः, परमेश्वर ईश्वरं नमस्कुर्मः, न तु कण्ठं। तस्य कण्ठः नीलवर्णे अस्ति। गजाननः इति पदं गजं नमस्कुर्मः वा मुखं नमस्कुर्मः वा? मुखं नमस्कुर्मः। यस्य मुखं यस्य मुखं गजस्य मुखमिव अस्ति। आननम् इत्युक्ते मुखं। यस्य मुखं गजस्य मुखम् इव अस्ति तं गणेशं विघ्नेश्वरं गणनायकं वयं नमस्कुर्मः। अतः तत्र गजस्य वा प्रधानं नास्ति, मुखस्य वा प्रधानं नास्ति, कण्ठस्य प्राधान्यं नास्ति। अहं यदा वदामि कृपया मैक् आफ् कृत्वा वदन्तु, यतः प्रतिध्वनिः आगच्छति। यदा प्रश्नः भवति तदा उत्तरं वक्तव्यं। प्रश्नः यदा समाप्तः अहं यदा वदामि कृपया भवन्तः वदन्तु, न वदन्ति न म्यूट् कुर्वन्ति चेत् अन्येषामपि समस्या न भवति। धन्यवादः, क्षम्यताम्। नीलस्य वर्णस्य प्राधान्यं नास्ति, कण्ठस्य प्राधान्यं नास्ति। यस्य कण्ठः नीलवर्णे अस्ति तादृशपरमेश्वरस्य अर्थः प्रधानः। सः अन्यपदस्य अर्थः प्रधानः अस्ति। सः कः समासः? बहुव्रीहिसमासः। बहुव्रीहिसमासः। तर्हि अन्यपदात् सम्यक्। एते चत्वारः प्रकाराः सन्ति समासस्य। पूर्वपदस्य अर्थः यत्र प्रधानः भवति सः अव्ययीभावः। उत्तरपदस्य अर्थः यत्र प्रधानः भवति सः तत्पुरुषः। उभयपदस्य पदद्वयस्यापि प्रधानः भवति सः द्वन्द्वसमासः। अन्यपदस्य अर्थः यत्र प्रधानः भवति सः बहुव्रीहिसमासः इति चत्वारः। अत्र कस्यापि प्रश्नः अस्ति? నాలుగు किं गायत्री महोदय वदतु प्रश्नम्। ఏకవారం సమాసాలు నాలుగు ఒకసారి చెప్పండి. ఉభయ పదస్య అర్థः ప్రధానः ద్వంద్వ సమాసం. भवत्याः समीपे पुस्तकमस्ति खलु? गायत्रीदेव महोदय पुस्तकमस्ति वा? गायत्रीदेव महोदय आं महोदय, आं महोदय। पुस्तके 122 मध्ये अस्ति लिखितं समासभेदाः इत्यत्र तदेव लिखितमस्ति। आं महोदय। आशंसा तत्र पार्श्वे भवन्तः रन्निङ्ग् नोट्स् पेन्सिल् द्वारा लिखन्तु। सर्वेषां कृते पूर्वमेव सूचितवान्। నేను చెప్పేది ఏమైనా గుర్తుంచుకోవాల్సిన విషయాలుంటే ఒక నోట్స్లో రాసుకోండి, లేదు దీని పక్కనే ఒక పెన్సిల్తో రాసుకుంటే మీకు అది చూడగానే గుర్తొస్తుంది। ఏవం वैष्णवी महोदय भवत्याः प्रश्नः कः? महोदय इदानीं भवान् उक्तवान् सीतापतिः इत्यत्र पतिः प्राधान्यम् इति उक्तवान् खलु? इदानीं वदामि। इदानीं तदेव उत्तरमस्ति। अत्रैव भवत्याः प्रश्नस्य उत्तरम् अग्रे अस्ति। इदानीं पूर्वपदप्रधानः, उत्तरपदार्थप्रधानः, उभयपदार्थप्रधानः, अन्यपदार्थप्रधानः इति वदन्ति। अर्थः कथं प्रधानः इति निर्णयः कथम् इति समस्या भवति। यतः रामालयः इत्यत्र आलयं तु सर्वत्र अस्ति, किन्तु भवान् वदति अर्थः प्रधानः, पति अर्थः प्रधानः इति वदति। कथं निर्णयः इत्युक्ते तदग्रे वदति। समस्तपदे पूर्व उत्तरपदार्थयोः कतरः एन्नुवदि अथवा देनि अर्थमु प्रधानः इति अवगन्तुं यत्किञ्चित् क्रियापदं योजनीयम्। तत्पदेन सह समासपदेन सह क्रियापदं योजनीयं। यथा सीतापतिः गच्छति, सीतापतिं नमामि, सीतापतिं पश्यामि, रामालयः सुन्दरः अस्ति इति एकं क्रियापदं योजनीयं। तेन किं भवति इति अग्रे अस्ति। ततः क्रियया सह कस्य अन्वयः? सीतापतिः गच्छति इत्युक्ते कः गच्छति? सीता गच्छति वा पतिः गच्छति? पतिः। रामालयः सुन्दरः अस्ति, कः अस्ति? रामः सुन्दरः अस्ति वा आलयः सुन्दरः अस्ति? वाक्ये एवं समासपदेन सह एकं क्रियापदं योजयामः। तर्हि क्रियापदस्य अन्वयः केन सह अस्ति, सम्बन्धः, तद्वारा निर्णयं कर्तुं शक्नुमः कस्य अर्थः प्रधानः। यथा उपनगरं
క్షేత్రాణి సంతి కాని సంతి క్షేత్రాన్ని క్షేత్రాणि कुत्र सन्ति उपनगर समीपे। नगरे न सन्ति नगरस्य समीपे सन्ति समीपमित्यर्थः उप इति पदस्य वा नगरमिति पदस्य वा अर्थः उप इति पदस्य इति पदस्य पदस्य स्पष्टम् एवम् एकं क्रियापदं स्वीकृत्य ततः क्रियया सह कस्य अन्वयः సమాసంలో ఉన్న రెండు పదాలలో ఏ పదం క్రియతో సంబంధం కలిగి ఉంది అని మనం నిర్ణయించుకోగలిగితే ఆ పదము యొక్క అర్థము ప్రధానం. నీలకంఠం నమామి అత్ర కంఠస్య నమస్కారः నాస్తి నీలస్యాపి వర్ణస్యాపి నమస్కారः నాస్తి పరమేశ్వరస్య నమస్కారः అతः నీలకంఠः ఇత్యత్ర అన్యపదార్థः ప్రధానः. రామలక్ష్మణో గచ్చతः రామः अपि गच्छन् अस्ति लक्ष्मणोपि गच्छन् अस्ति अतः रामलक्ष्मणयोः उभयोः अपि प्रधानः. अतः यदि एवं वदति रामेण सह लक्ष्मणः गच्छति इत्युक्ते भिन्नं. तत्र गच्छति एकः गच्छति कः रामः गच्छति लक्ष्मणः तेन सह अस्ति इति तत्र समासः नास्ति सामान्यं वाक्यं किन्तु समासे द्वयोः पदयोः अर्थः भवति मुख्यं द्वन्द्वसमासः. प्रधान अप्रधान भावस्य किं मुख्यं किम् अमुख्यम् इति निर्णयः कर्तुं शक्यः इति स्पष्टं वा सर्वेषाम्? आं महोदय. इतोपि उदाहरणं पश्यतः यथा सीतापतिः इति समस्तं पदं गच्छति इति क्रियापदम् अत्र सीतायाः पतिः इति विग्रहवाक्यं सीता इति पूर्वपदं पति इति उत्तरपदम् अत्र क्रियायां पतिः इति उत्तरपदस्य अर्थः एव अन्वितो भवति. गच्छति कः सीता गच्छति वा न पतिः गच्छति वा आम्. अतः सीतापतिः इति वाक्ये पतिः इति पदस्य अर्थः प्रधानः न तु सीता. गमनं सीतायाः पतिः रामः करोति न तु सीता इति ज्ञायते. एवम् अत्र पतिशब्दस्य अर्थः प्रधानः अस्ति. सः कः इत्युक्ते रामः. अतः उत्तरपदार्थप्रधानः इति निर्णयः. इदानीम् एतेषां श्लोकानाम् अध्ययनं कृत्वा एतान् श्लोकान् उच्चैः पठत तेषु स्थूलाक्षरेषु मुद्रितानि पदानि अग्रे दर्शिते रिक्तस्थाने लिखत. धर्मक्षेत्रे कुरुक्षेत्रे इति पदद्वयं धर्मक्षेत्र इति पदद्वयं कुरुक्षेत्र इति पदद्वयं समवेताः इति एकमेव पदं सम् इति उपसर्गः धातुः युयुत्सवः एकमेव पदं मामकाः एकमेव पदं पाण्डवाः किम् अकुर्वत सञ्जय अन्यानि पदानि सर्वाणि अपि असमस्तपदानि व्यस्तपदानि समस्तपदानि न. दृष्ट्वा तु पाण्डवानीकं समस्तम् अन्यत् सर्वमपि व्यस्तं. पाण्डुपुत्राणां समासः ద్రుపదపుత్రేణ ఇక్కడ సమస్త పదం వ్యస్త పదం అని ఎలా నిర్ణయం చేసుకోవాలంటే రెండు పదాలు కలిసినప్పుడు ముందరి పదములో విభక్తి ప్రత్యయము ఉన్నట్లయితే అక్కడ సమాసము లేదు. ఉదాహరణ కోసం పాండవాశ్చ అని పదం చూడండి. పాండవాహ చ అనుంది రెండు. పాండవాహ అన్న చోట ప్రథమ విభక్తి బహువచన ప్రత్యయం ఉంది కాబట్టి అక్కడ సమాసం లేదు. ఆచార్యం ఉపసంగమ్య ఉపసంగమ్య అనేటువంటిది వేరే క్రియాపదం. ఆచార్యం అక్కడ ద్వితీయ విభక్తి ఉన్నది. అలా ముందరి పదములో గనక విభక్తి ప్రత్యయము ఉన్నట్లయితే అక్కడ సమాసము లేనట్లు, అక్కడ సంధి మాత్రము ఉన్నట్లు. ఉదాహరణ కోసం ఇంకా గమనక్రియాయాం అత్ర సమస్తం వా అసమస్తం వా కోపి వక్తుం శక్నోతి. గమనక్రియా महोदय समस्त पदं समस्त यतः समस्त समासम् अन्ते गमनस्य गमनस्य गमनेन इति विभक्ति प्रत्ययः नास्ति अतः समस्त. उत्तरपदम् अत्र समासः अस्ति नास्ति नास्ति. गमनक्रिया करोति गमनम् एव मुख्यम्. अहं समासनाम न पृच्छन् अस्मि. उत्तरपदम् అనేటువంటి చోట సమాసం ఉన్నదా లేదా?
ఉంది మహోదయ. ఉందండి, ఉంది. अस्ति ఉత్తర महोदय ఉత్తర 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 विग्रहवाक्यम् इत्यत्र नास्ति महोदय। ఉత్తరం ఉత్తరం చ తత్ పదం చ చెప్పచ్చు కదా. తత్ సమాప్తం అయిపోయింది, అక్కడ ఉంది, సమాసం ఉంది. నెక్స్ట్ ఇంకో ప్రశ్న, విగ్రహవాక్యం అన్న చోట ఉందా లేదా? లేదు మहोदय। లేదు. విగ్రహం వాక్యం లేదు. విగ్రహ ఇది ఏకం పదం, వాక్యమితి భిన్నం పదం, తత్ర సమాసः అస్తి. अस्ति స్థూలాక్షరాణి సమాసः అస్తి నాస్తి? समासः अस्ति महोदय। ముద్రితాని పదాని समासः नास्ति। విభక్తి ఉంది, విభక్తి ఉంది అక్కడ. సమాసः అస్తి నాస్తి? अस्ति అస్తు. ముద్రితాని పదాని, నాస్తి మహోదయ. నాస్తి. नास्ति नास्ति ముద్రితాని అక్కడ విభక్తి ప్రత్యయం ఉంది, బహువచనం. పదాని అక్కడ సమాసము బహువచనం. లేదు. రిక్త స్థానం ఉంది ఉంది महोदय। మహోదయ. ఏవం భవంతः यदा एकं गद्यं श्लोकं पठन्ति कुत्र अस्ति कुत्र नास्ति इति अवगच्छन्ति। प्रथमसोपानम् अद्य कथां पठन्तु अथवा सम्भाषणसन्देशस्य कथां पठन्तु, अत्र विद्यमानप्राचीनप्रथमद्वितीयपाठयोः कथां पश्यन्तु, समासः कुत्र अस्ति पेन्सिल् द्वारा अंडर्लैन् कुर्वन्तु, यत्र समासः नास्ति तत् त्यजन्तु, अंडर्लैन् చేయకూడదు. ఎక్కడెక్కడైతే సమాసం ఉందో అన్ని చోట అండర్లైన్ చేయాలి. ఉదాహరణ కోసం యథా సీతాపతి సమాసः अस्ति, విగ్రహవాక్యం సమాసः अस्ति, పూర్వపదం సమాసः अस्ति, उत्तरपदं समासः अस्ति, गमनक्रियायां समासः अस्ति. एवं भवन्तः कुर्वन्तु. नाम समासः कुत्र अस्ति कुत्र नास्ति इति ज्ञातव्यं प्रथमम्. अद्य भवतां कृते एतद् गृहकार्यं कर्तुं शक्नुमः. आं महोदय। एतद् आम्। ప్రథమ పాఠం వా ద్వితీయ పాఠం వా మనకు ఇందులో ఉన్నటువంటి పాఠమే తీసుకొని, ఇందులో వద్దు, ఈ పుస్తకంలోన మొదటి 2 పాఠాలు కానీ మొదటి 3 పాఠాల్లో కానీ సమాసం ఉన్న చోట ఉన్నవి ఏవి అని అండర్లైన్ చేయాలి. తేన భవతాం సమాసः अस्ति नास्ति इति ज्ञानं भवति. अस्तु, तर्हि आम्. अग्रिमपुटसङ्ख्या अस्ति पेज् नम्बर् 123, 23 विग्रहवाक्यं पठित्वा तत्पुरतः स्थितं रिक्तस्थानं एतेषु उचितेन समस्तपदेन पूरयत. धर्मस्य क्षेत्रं तस्मिन् धर्मक्षेत्रे इति लेखनीयम्. उत्तरं किं? धर्मक्षेत्रे. ఎలా చెప్పాము అంటే ధర్మక్షేత్రం ప్రథమా విభక్తిలో చేసుకున్నాం ముందర విగ్రహవాక్యం, ధర్మస్య క్షేత్రం. కానీ శ్లోకంలో ఏ విభక్తి ఉన్నది? సప్తమి విభక్తి ఉంది. అందుకని తస్మిన్, ఏకవచనం కాబట్టి తస్మిన్. ముందర మన మానాపమానయోహ ద్వివచనంలో ఉంది కాబట్టి తయోహో, బహువచనం అయితే తేషు. అలా విగ్రహవాక్యాన్ని చేసుకుని ముందర ప్రథమా విభక్తిలో ధర్మస్య క్షేత్రం ధర్మక్షేత్రం, ఆ తర్వాత విభక్తి ప్రత్యయానికి తస్య తేన తస్మై తస్మాత్ ఈ విధంగా విభక్తి ప్రత్యయాన్ని యాడ్ చేసుకోవాలి. ధర్మస్య క్షేత్రం ధర్మక్షేత్రం తస్మిన్ ధర్మక్షేత్రే, కురూణాం క్షేత్రం కురుక్షేత్రం తస్మిన్ కురుక్షేత్రే, పాండవానాం ఆనీకం పాండవానీకం ప్రథమా విభక్తి, తత్ అనేటువంటి ద్వితీయ విభక్తి, తత్ పాండవానీకం. ఇక్కడ తత్ అనేటువంటిది ప్రథమా విభక్తి కాదు, ద్వితీయ విభక్తి కోసం తత్ అనేటువంటిది యాడ్ చేయడం జరిగింది. ప్రథమా విభక్తి అయి ఉన్నట్లయితే తత్ అనేటువంటిది మళ్ళీ అవసరము లేదు. దృష్ట్వాతు పాండవానీకం, అక్కడ ఏ విభక్తి ఉంది? పాండవ సేనను చూసి, సేనను ఆనీకం అంటే ద్వితీయ విభక్తి కర్మపదం. పాండోః పుత్రాః पाण्डुपुत्राणां పుత్రాః ప్రథమం ప్రథమా విభక్తి तेषां पाण्डुपुत्राः पाण्डुपुत्रः ఏకవారం तेषां एकवारं सर्वे उत्तरं वदन्ति चेत् क्लेशः. पाण्डोः पुत्राः पाण्डुपुत्राः बहुवचनं, ఒకరు కాదు 5 తేషాం పాండుపుత్రాణం. పాండోః పుత్రః అన్నట్లయితే ఏకవచనమే. ఇక్కడ పాండుపుత్రాణం బహువచనం ఉంది కాబట్టి ప్రథమ బహువచనంలో దశరథస్య పుత్రః దశరథపుత్రः రాముడు ఒక్కడే.
కానీ రామలక్ష్మణభరతశత్రుఘ్నులైనప్పుడు దశరథస్య పుత్రాः दशरथपुत्राः बहुवचनम् अत्रापि पाण्डोः पुत्राः बहवः पञ्च सन्ति पाण्डुपुत्राः षष्ठी बहुवचनं तेषां पाण्डुपुत्राणाम् अन्तिमं द्रुपदस्य पुत्रः कः भवति द्रुपदपुत्रः द्रुपदपुत्रेण द्रुपदपुत्रेण तृतीया भवन्तः यद्यत् भवन्तः पठन्ति एवं कर्तुं शक्नुवन्ति चेत् कुर्वन्तु यत्र शक्यते तत्र कुर्वन्तु यन्न शक्यते तत् इदानीं सद्यः त्यजन्तु उत्तरं च तत्पदम् उत्तरपदं तस्य उत्तरपदस्य इति भवन्तः कर्तुं शक्नुवन्ति कुर्वन्तु यत्र सामर्थ्यं नास्ति वयं यतः कुत्रचित् षष्ठी तत्पुरुषसमासः भवति कुत्रचित् विशेषणविशेष्यभावः भवति भिन्नभिन्नसमासाः भवन्ति अतः यत् कर्तुं शक्नुवन्ति तद् प्रथमद्वितीयपाठयोः 10 समस्तपदानि स्वीकृत्य विग्रहवाक्यं लिखन्तु एवम् एतेन क्रमेण अग्रे अस्मिन् आहत्य 39 समस्तपदानि सन्ति अत्र क्रीडा अस्ति एका पदकेळि इति वदन्ति तद् एतेषु भवद्भिः किं करणीयं समस्तपदानि दृष्ट्वा तस्य चिह्नं करणीयम् द्वित्राणि वक्तुं शक्नुवन्ति वा प्रयत्नं करिष्यामि महोदय प्रयत्नं करोमि प्रयत्नं करिष्यामि एकैकः एकैकं वदतु द्वयं पञ्चषड् न वदन्तु ఒకరు ఒకటే చెప్పండి నాలుగైదు చెప్పొద్దు अहं प्रथमं वदामि विश्वेश्वरः पार्थसारथिः प्रथमम् अहं वदामि विश्वेश्वरः प्रथमपङ्क्तौ एव अस्ति अस्तु पार्थसारथिः द्वितीयम् अग्रे विश्वरूपं विश्वरूपं समीचीनम् अन्यः कोऽपि इंकोकरेवरेण विशुद्धात्मा किं वैष्णव महोदय वदतु विशुद्धात्मा महोदय विशुद्धात्मा सम्यक् अग्रे देहान्तरप्राप्तः देहान्तरप्राप्तिः खलु प्राप्तिः सम्यक् अग्रे योगक्षेमम् अन्तिमं कोऽपि वक्तुं शक्नोति अन्तिमं पश्यन्तु एकवारं केशवार्जुनौ अस्तु एवं भवद्भिः आहत्य 39 सन्ति 39 तत्र न्यूनातिन्यूनं 20 अधः लेखनीयानि सन्ति एतत् गृहकार्यमस्ति एतावत्पर्यन्तं वयं यत् पठितवन्तः तत्र कस्यापि प्रश्नः चेत् प्रष्टुं शक्नुवन्ति प्रथमम् इदानीं महोदय वदतु महोदय भवान् उक्तवान् क्रियापदस्य योजनं करोति चेत् किं प्रधानम् इति वयं ज्ञातव्यं परन्तु विशेषणविशेषस्य भावे कथं वयं ज्ञातुं शक्नुमः महोदय भवती अभ्यासं कृत्वा वदतु अत्र न ज्ञातवती इति वदतु अहम् उत्तरं वदामि कार्यं कृत्वा प्रश्नः करणीयः धन्यवादः एकवारं मार्गं दर्शितं मार्गे एकवारं प्रयत्नः करणीयः यदि न प्राप्तम् उत्तरं वदामि साक्षात् उत्तरं न दातव्यम् इति नियमः अध्यापकस्य अस्तु महोदय अतः अस्तु एतावत्पर्यन्तं वयं समासः इत्युक्ते किं समासे अङ्गभूतानां पदानां विषये उत्तरपदं पूर्वपदं विग्रहवाक्यं प्रातिपदिकं समस्तपदं व्यस्तपदं विभक्तिप्रत्ययः इति टेक्निकल् टर्म्स् इति वयं वदामः तस्मिन् विषये पठितवन्तः विग्रहवाक्यं कथं भवति इति पठितवन्तः समासस्य सोपानानि 6 सोपानानि वयं पठितवन्तः अनन्तरं समासस्य भेदाः तत्पुरुष पूर्वपदार्थप्रधानः व्ययीभावः उत्तरपदार्थप्रधानः तत्पुरुषः उभयपदार्थप्रधानः द्वन्द्वः अन्यपदार्थप्रधानः बहुव्रीहिः इति समासभेदानपि वयं पठितवन्तः अत्र उदाहरणत्वेन श्लोकतः 5 समस्तपदानि तेषां विग्रहवाक्यरचना कथं भवति इति निरूपितमस्ति एतेन क्रमेण वयं किञ्चित् अभ्यासं कृत्वा
श्वः सायङ्काले पादोनसप्तवादने पुनः अस्माकं कक्षा भवति आदिमः ऋषिः इति पाठं वयं श्वः पठामः। अद्य किञ्चित् एकं लघु कार्यम् आगतमस्ति, तत् करोमि अहं। पुनः वयं श्वः पादोनसप्तवादने अस्माकं कक्षा भविष्यति। अत्र कोऽपि प्रश्नः चेत् प्रष्टुं शक्नोमि। धन्यवादः। पराजिताः विशुद्धात्मा पराजिताः काले अस्तु, तत्सर्वं गृहकार्यं किञ्चित् समयम् उपविश्य स्वयं कुर्वन्तु। इदानीम् अपराजिता इति श्रीवल्ली भगिनी उक्तवती, अन्ये सर्वे श्रुतवन्तः, तत्रैव दृष्टिः भवति। स्वयं कुर्मः। धर्म आम् सम्यक् भवतु तर्हि। धन्यवादः महोदय। तर्हि धन्यवादः इदानीं महोदय। शान्तिमन्त्रेण अद्यतनकक्षां वयं समापयामः। धन्यवादः महोदय। शान्तिमन्त्रं वदामः, अनन्तरं गच्छामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। नमो नमः। धन्यवादाः प्रसादराव महोदय नमस्ते। धन्यवादः महोदय। उत्तममस्ति महोदय। धन्यवादः। स्वागतं। धन्यवादः महोदय। स्वागतं।